नमो नमः। इदानीम् अहम् अस्माकं चन्दिमयतीन्द्रस्य पर्वणि अस्मि। अद्य संस्कृतदशदिनात्मकशिबिरे अद्य अन्तिमदिनं चन्दिमयतीन्द्रः संस्कृतशिबिरम् आरम्भं कृतवान्। कृत्वा दशदिनात्मकशिबिरे अन्तिमदिनम् अद्य महोत्सवं सभागारे अस्ति। इदानीम् अहं तत्समये लघु चलच्चित्रं कर्तुम् अहं चिन्तितवान्। अद्य अस्माकं चन्दिमयतीन्द्रस्य परिवेणी महोत्सवाय अद्य आगतवान्। अस्माकं रवीन्द्रमहोदयः अपि अद्य आगतवान्। भवन्तः कृते द्रष्टुमपि शक्यता अस्ति। किञ्चित् वदतु इति अहम् अस्माकं महोदयः कृते वदामि। किञ्चित् वदतु। अद्य भवान् कुत्र आगतवान्, किमर्थम् आगतवान् इति वदतु। अस्मिन् देशे प्रथमशिबिरः चालने अन्तिमदिनम् आसीत्। अतः किमपि उत्सवम् अत्र आसीत्। अतः तत्र किमपि वक्तव्यम् इति देशनं करोतु इति अवस्था मिलितवान्। अहं तं कृत्वा समाप्तं कृतवान् इदानीमेव। उत्तमं खलु? उत्तम अवस्था। अस्माकं चन्द्रमः एकं गीतं गायतु इति अध्यक्षः यतीन्द्रः अस्माकं आचार्यस्य कृते उक्तवान्। परन्तु आचार्यः तत् योजनां विस्मृतवान्। गाता इति गाता सम्यक् गायति इति सः उक्तवान्। कदापि अहं कवि भवतः गायनमपि अतीव सम्यक्। एकम् इदानीं गायति। सम्यक् गायति। एकम् इदानीं मधुरतरम्। एकम् इदानीं गायति। भवान् अपि गायति इति अहं भवतः कृते वदामि। पश्चात् निश्चयेन गायामः। अस्तु, वयं पश्यामः एषः अस्माकं ज्योतियतीन्द्रः कथं गायिष्यति इति पश्यामः। इदानीं समाप्तं करोमि मम लघुचलच्चित्रं। भवन्तः कृते धन्यवादः।